स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूपो हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं
तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूप हनुमान तस्मै वे नमो नमः। स्मरामि तुभ्यं पवननन्दनस्य नमामि कपीन्द्रस्य शिवस्वरूप हनुमान तस्मै वे